नास्ति परायणं परतरं राम रामे चित्तलय सदा भवतु मे भो राम मामुद्धर शुभमूर्त सावधान तदेव लग्नं सुदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते गृहं स्मरामि सौभाग्यद्रव्यं समर्पयामि गन्धद्वारान् द्वादशानि तपसान् नमो नमः गन्धं समर्पयामि पुष्पं पुष्पाणि दर्शयामि माल्यादीनि सुगन्धिनि मालत्यादीनि प्रोभारतानि पूजार्थं पुष्पाणि प्रतिगृहीतानि देवताभ्यो नमो नमः तानि तानि विनश्यन्ति प्रदक्षिणां पदे पदे अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां परमेश्वर।